किमपि न लभते। श्रान्तः जायते श्रमः जायते, श्रान्तः जायते श्रमः जायते। किञ्च करोति सः किञ्च करोति, किञ्च करोति सः किञ्च करोति। वामतः पश्यति दक्षिणतः पश्यति, वामतः पश्यति दक्षिणतः पश्यति, अग्रतः पश्यति पृष्ठतः पश्यति। श्वेतः जायते श्रमः जायते, श्वेतः जायते कृशा जायते। किञ्च पश्यति सः किञ्च पश्यति, किञ्च पश्यति सः किञ्च पश्यति। पश्यति द्राक्षालता सः पश्यति द्राक्षालकम्। उपरि उपरि लतासु दृश्यते च तत्फलम्, उपरि उपरि लतासु दृश्यते च तत्फलम्। अनुक्षणं तन्मुखे रसः जायते, अनुक्षणं तन्मुखे रसः जायते। किञ्च करोति सः किञ्च करोति। एकवारम् उत्पतति द्विवारम् उत्पतति, एकवारम् उत्पतति द्विवारम् उत्पतति त्रिवारम् उत्पतति पुनः पुनः उत्पतति। श्वेतः जायते श्रमः जायते, श्वेतः जायते श्रमः जायते। किं कथयति सः किं कथयति। आम्लं द्राक्षाफलम्, आम्लं द्राक्षाफलम् इत्येवं कथयति सः पलायते, इत्येवं कथयति पलायते।